मधुरं मधुरेभ्योऽपि मङ्गलेभ्योऽपि मङ्गलम्। पावनं पावनेभ्योऽपि हरेर्नामैव केवलम्। आब्रह्मस्तम्भपर्यन्तं सर्वं मायामयं जगत्। सत्यं सत्यं पुनः सत्यं हरेर्नामैव केवलम्। स गुरु स पिता चापि सा माता बान्धवोऽपि सः। शिक्षयेत् चेत् सदा स्मर्तुं हरेर्नामैव केवलम्। निःश्वासेन हि विश्वासः कदा रुद्धो भविष्यति। कीर्तनीयमतो बाल्यात् हरेर्नामैव केवलम्। हरिः सदा वसेत् तत्र यत्र भागवता जना। गायन्ति भक्तिभावेन हरेर्नामैव केवलम्। अहो दुःखमहादुःखं दुःखादुःखतरं यतः। काचार्थ विस्मृतं रत्नं हरेर्नामैव केवलम्। दीयतां दीयतां कर्णौ नीयतां नीयतां वचः। गीयतां गीयतां नित्यं हरेर्नामैव केवलम्। तृणीकृत्य जगत्सर्वं राजते सकलोपरि। चिदानन्दमयं शुद्धं हरेर्नामैव केवलम्। इति श्री कैवल्याष्टकं सम्पूर्णम्।